अथ श्री सत्यनारायण व्रत कथा। ओम नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। एकदा मुनयः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुर्मनोरमां। तत्रान्तरे महातेजा व्यासशिष्यो महायशाः सूतः शिष्यगणैर्युक्तः समायातो हरिं स्मरन्। तमायान्तं समालोक्य सूतं शास्त्रार्थपारगं नेमुः सर्वे समुत्थाय शौनकाद्यास्तपोधनाः। सोऽपि तान् सहसा भक्त्या मुनीन् परमवैष्णवान् ननाम दण्डवद्भूमौ सर्वधर्मविदाम्बरः। वरासने महाबुद्धिस्तैर्दत्ते मुनिषत्तमः उवाच सदसो मध्ये सर्वैः शिष्यगणैर्वृतः। तत्रोपविष्टं तं सूतं शौनको मुनिषत्तमः बद्धाञ्जलिरिमां वाचम् उवाच विनयान्वितः। शौनकुवाच महर्षि सूत सर्वज्ञ कलिकाले समागते केनोपायेन भगवन् हरिभक्तिर्भवेन्नृणाम्। कलौ सर्वे भविष्यन्ति पापकर्मपरायणाः वेदविद्याविहीनाश्च तेषां श्रेयः कथं भवेत्। कलावन्नगतप्राणाः लोकाः स्वल्पायुषस्तथा निर्धनाश्च भविष्यन्ति नानापीडाप्रपीडिताः। प्रयाससाध्यं सुकृतं शास्त्रेषु श्रूयते द्विज तस्मात् केऽपि करिष्यन्ति कलौ न सुकृतं जनाः। सुकृतेषु विनष्टेषु प्रवृत्ते पापकर्मणि सर्वेषां सवंशाः प्रलयं सर्वे गमिष्यन्ति दुराशयाः। स्वल्पश्रमैरल्पवृत्तैः अल्पकामैश्च सत्तम यथा भवेन्महापुण्यं तथा कथय सूतनः। यस्योपदेशतः पुण्यं पापं वा कुरुते जनः स तद्भागी भवेन्मर्त्यः इति शास्त्रे सुनिश्चितम्। पुण्योपदेशी सदयः कैतवैश्च विवर्जितः पापायन विरोधी च चत्वारः केशवोपमा। ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छते ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेक्षते। ज्ञानरत्नैश्च परसन्तोषकिन्नरः सौज्ञेयः सुमते नूनं नररूपधरो हरिः। व्रतेन तपसा किं वा प्राप्स्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते। त्वमेव मुनिशार्दूल वेदाङ्गपारगः त्वदृतेन हि भक्तान्यो यतस्त्वं व्यासशासितः। सूतुवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणी यतः समस्तभूतानां हितं वाञ्छसि सर्वदा। शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते। नारदेनैव मुक्तः सन् भगवान् कमलापतेः सुरर्षे यथैवाह तच्छृणुध्वं समाहिताः। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां प्रथमः। एकदा नारदो योगी नरानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकम् उपागतः। तत्र दृष्ट्वा जनाः सर्वे नानादुःखसमन्विताः नानायोनिसमुत्पन्नाः क्लिश्यन्ते पापकर्मभिः। केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति सञ्चिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं
दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नारद उवाच नमस्ते वाङ्मनोतीत रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णुः नारदं प्रत्यभाषत। श्रीभगवानुवाच किमर्थम् आगतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारद उवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथं समयेन्नाथ लघूपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवानुवाच साधु पृष्टं त्वया वत्स लोकानुग्रहकाम्यया यत्कृत्वा मुच्यते मोहात् तच्छृणुस्व वदामि ते। व्रतमस्ति महापुण्यं स्वर्गे च भुवि दुर्लभं नव तव स्नेहान्मया विप्र प्रकाशी क्रियतेऽधुना। सत्यनारायणस्येदं व्रतं सम्यक् विधानतः। कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमालभेत्। तच्छ्रुत्वा भगवद्वाक्यं नारदः पुनरब्रवीत्। नारद उवाच किं फलं किं विधानं च कृतं केन व्रतोत्तमं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं हि तद्व्रतम्। श्रीभगवानुवाच दुःखशोकाय शमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं। यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धासमन्वितः सत्यनारायणं देवं यदि तुष्टो निशामुखे। ब्राह्मणैर्बान्धवैश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमं। रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुणं तथा। सपादं सर्वभक्ष्याणि एकीकृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह। ततश्च बन्धुभिः सार्धं विप्रेभ्यः प्रतिपादयन् प्रसादं भक्षयेत् भक्त्या नृत्यगीतादिकं चरेत्। ततस्तु स्वगृहं गच्छेत् सत्यनारायणं स्मरन्। एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेत् ध्रुवं। विशेषतः कलियुगे नान्योपायोऽस्ति भूतले कथां सम्यक् प्रवक्ष्यामि कृतं येन पुरा द्विज। कश्चित् काशीपुरीवासी विप्रासीत् च निर्धनः क्षुधातृष्णाकुलो भूत्वा सततं भ्रमते महीं। दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपः सन् पप्रच्छ द्विजमादरात्। किमर्थं भ्रमसे विप्र महीं कृत्स्नां सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां यदि रोचते। विप्रुवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं भ्रमते महीं उपायं यदि जानासि कृपया कथय प्रभो। वृद्धब्राह्मणोवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं द्विजशार्दूल कुरुस्व व्रतमुत्तमं। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यास्य विप्राय आभास्य सङ्गतं सत्यनारायणो देवः तत्रैवान्तरधीयत। ततः प्रातः करिष्यामि व्रतं मनसि चिन्तितम् इति संचिन्त्य विप्रोऽसौ रात्रौ निद्रां न चालभत्। ततः प्रातः समुत्थाय
सत्यनारायणव्रतं करिष्येऽहं सङ्कल्प्य भिक्षार्थम् अगमद्विजः। तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान्। तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत्। सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव स द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः। ततः प्रभृतिकालं च मासि व्रतं कृतं। श्रुतुवाच एवं नारायणाद्देवाद् व्रतं ज्ञात्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात्। व्रतं चैतद्यदा विप्र पृथिव्यां सञ्चरिष्यते तदैव सर्वदुःखं हि नराणां च विनश्यति। एवं नारायणेनोक्तं नारदाय महात्मने श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां द्वितीयः। मयापि कथितं विप्र किमन्यत् कथयामि ते। शौनकुवाच तस्माद्विप्रवृतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रजायते। सूतुवाच शृणुध्वं मुनयः सर्वे तस्माद्येन कृतं भुवि। एकदा स द्विजवरो यथा विभवविस्तरैः बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः। एतस्मिन्नन्तरे काले काष्ठक्रेतुः समागतः। बहिष्काष्ठं च संस्थाप्य विप्रस्य मन्दिरं ययौ। तृष्णया पीडितात्मा स विप्रं दृष्ट्वा तथाविधं प्रणिपत्य द्विजप्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्तराद् वद मे प्रभो। विप्रोवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं दुःखशोकादिशमनं सर्वत्र विजयप्रदं धनधान्य सन्ततिकरम्। सर्वेषां ईप्सितप्रदं यस्य प्रसादान् मे सर्वं धनधान्यादिकं महत्। ततस्तु तद्व्रतं ज्ञात्वा काष्ठकर्तातिहर्षितः पपौ जलं प्रसादं च भुक्त्वा तन्नगरं ययौ। सत्यनारायणं देवं चिन्तयन् स्थिरमानसः काष्ठं विक्रीय नगरे प्राप्स्यते चाद्य यद्धनं तेनैव सत्यदेवस्य व्रतं सम्यक् करोम्यहम् इति सञ्चिन्त्य मनसा काष्ठं कृत्वा तु मस्तके जगामनगरे रम्ये धनिनां यत्र संस्थिते। तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवानसौ। ततः प्रसन्नहृदयः सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकं प्रत्येकं तु सपादं च गृहीत्वा स्वगृहं ययौ। ततो बन्धून् समाहूय चकार विधिवद्व्रतं तद्व्रतस्य प्रभावेण धनपुत्रान्वितोऽभवत्। इह लोके सुखं भुक्त्वा शान्ते सत्यपुरं ययौ। पुनरन्यत् प्रवक्ष्यामि शृणुध्वं मुनिषत्तमाः। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां तृतीयः। आसीदुल्कामुखो नाम नृपतिर्बलिनाम्बरः जितेन्द्रियः सत्यवादी ययौ देवालयं प्रति। दिने दिने धनं दत्त्वा द्विजान् सन्तोषयन् सुधीः भार्या तस्य प्रमुग्धा च सरोजवदना सती। सत्यव्रतं भद्रशीला सिन्धुतीरे करोन्मुने। एतस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधनैर्रत्नाद्यैः परिपूरितां नावं संस्थाप्य तत्तीरे जगाम तत्तटं प्रति। दृष्ट्वा तत्र व्रतं सम्यक् पप्रच्छ विनयान्वितः। साधुरुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं। राजोवाच पूजनं क्रियते साधो विष्णोरतुलते सह व्रतं च स्वजनैः सार्धं पुत्रादि प्राप्स्यते मया। प्रत्युवाच ततो नत्वा राजानं मधुरं वचः साङ्गं कथय मे राजन्
व्रतमेतत्करोम्यहम् ममापि सन्ततिर्नास्ति सत्यमेतद्ब्रवीम्यहं ततो विधानतो राजा कथयामास तद्व्रतं राज्ञो मुखाद् व्रतं श्रुत्वा परं हर्षमवाप्तवान् ततो निवर्त्यवाणिज्यात् सानन्दो गृहमागतः भार्यायै कथितं सर्वं व्रतं च सन्ततिप्रदम् तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् कस्मिंश्चित् दिवसे तस्य भार्या लीलावती सती गर्भयुक्तानन्दचित्ता अभवद्धर्मपरायणा पूर्णे गर्भे ततो जाता बालिका चाति निर्मला दिने दिने वर्धमाना शुक्लपक्षे यथा शशि ततो वणिक्सुतायाश्च जातकर्मादिकं चरन् नाम्ना कलावती चेति तन्नामकरणं कृतम् ततो लीलावती प्राह स्वामिनं मधुरं वचः न करोषि किमर्थं वा पुरा यच्च प्रतिश्रुतं विवाहसमयेऽप्यस्याः करिष्यामि व्रतं प्रिये इति भार्यां समाश्वास्य जगामो नगरं प्रति ततः कलावती कन्या वर्धिता पितृवेश्मने दृष्ट्वा कन्यां ततः साधुर्नगरे बन्धुभिः सह मन्त्रयित्वा द्रुतं दूतं प्रेषयामास धर्मविद् विवाहार्थं च कन्यायाः वरं श्रेष्ठं विचारयन् तेनाज्ञप्तश्च दूतोऽसौ काञ्चनं नगरं ययौ तस्मादेकं वणिक्पुत्रं समादाय आगतो हि सः दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुपुत्राय कन्यां विधिविधानतः ततो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमं विवाहसमयेऽप्यस्यास्तेन रुष्टो अभवद्विभुः ततः कालेन कियता निजकर्मविशारदः वाणिज्यार्थं गतः शीघ्रं जामात्रा सहितो वणिक् रत्नसारपुरे रम्ये गत्वा सिन्धुसमीपतः वाणिज्यं कुरुते साधुर्जामात्रा श्रीमता सह पुरीन्निर्माय नगरे चन्द्रकेतोर्नृपस्य च एतस्मिन्नेव काले तु सत्यनारायणः प्रभो भ्रष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् स्वः प्रभृति कियत्कालं महद्दुःखं भविष्यति तस्मिन्नेव दिने राज्ञो धनमादाय तस्करः तेनैव वर्त्मना यातः पृष्ठदेशं विलोकयन् तेन दूतान् समाहूय निजमाज्ञां च दत्तवान् तत्पश्चाद्धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव गतः शीघ्रम् अलक्षितः ततो दूताः समायाताः यत्रास्ते सज्जनो वणिक् दृष्ट्वा नृपधनं तत्र बद्ध्वा दूताः वणिक्सुतौ हर्षयुक्ताः धावमानाः ऊचुर्नृपसमीपतः तस्करौ द्वौ समानीतौ विलोक्याज्ञापय प्रभो तेनाज्ञप्तस्ततः शीघ्रं दृढं बद्ध्वा तुताबुभौ स्थापितव्यौ महादुर्गे कारागारे अविचारयन्। श्री स्कंदपुराणे दिरेवाखंडे श्री सत्यनारायण व्रतकथायां चतुर्थः मायया सत्यदेवस्य न श्रुतं च तयोर्वचः ततस्तयोर्धनं राज्ञा गृहीतं चन्द्रकेतुना तच्छापाच्च तयोर्गेहे भार्या च दुःखिताभवत् चौरेणापहृतं सर्वं गृहे यच्च स्थितं वनम् आधिव्याहि समायुक्ता क्षुत्पिपासातिपीडिता अन्नचिन्ता परा भूत्वा भ्रमते च गृहे गृहे तथा कलावती कन्या भ्रमते प्रतिवासरम् एकस्मिन् दिवसे रात्रौ क्षुधार्ता द्विजमन्दिरं गत्वा पश्यद्व्रतं तत्र सत्यनारायणस्य च उपविश्य कथां श्रुत्वा वरं सम्प्रार्थ्य वाञ्छितम् प्रसादभक्षणं कृत्वा ययौ रात्रौ गृहं प्रति ततो लीलावती कन्यां भर्त्सयामास तां भृशं
पुत्रिरात्रौ स्थिता कुत्र किं ते मनसि वर्तते द्विजाले व्रतं मातर्दृष्टं वाञ्छितसिद्धिदं तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यता ससुता सा वणिक्भार्या सत्यनारायणस्य च व्रतं हि कुरुते साध्वी बन्धुभिः स्वजनैः सह भर्तृजामातरौ क्षिप्रम् आगच्छेतां निजाश्रमम् इति देवं वरं याचे सत्यदेवं पुनः पुनः अपराधं च भर्तुर्मे जामातुः क्षन्तुमर्हसि व्रतेन तेन तुष्टोऽसौ सत्यनारायणः प्रभो दर्शयामास स्वप्ने हि चन्द्रकेतुं नृपोत्तमं बन्धनान् मोचय प्रातः वणिजौ नृपसत्तम देयं धनं च तत्सर्वं विधियुक्तं हृतं च यत् नो चेत् त्वां नाशयिष्यामि स्वराज्य धनपुत्रकम् एवम् आभास्य राजानं ध्यानगम्यो भवत् प्रभो ततः प्रभातसमये राजा च स्वजनैः सह उपविश्य सभामध्ये प्राह पौरजनान् प्रति बद्धौ महाजनौ शीघ्रं मोचयध्वं वणिक्सुतौ इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनौ समानीय नृपस्याग्रे प्रोतुस्ते विनयान्विताः आनीतौ द्वौ वणिक्पुत्रौ मुक्तौ निगडबन्धनात् ततो महाजनौ नत्वा चन्द्रकेतुं नृपोत्तमम् स्मरन्तौ पूर्ववृत्तान्तं विस्मयाद्भावविह्वलौ राजा वणिक्सुतौ वीक्ष्य प्रोवाच सादरं वचः दैवात् प्राप्तं महद्दुःखम् इदानीं नास्ति ते भयम् इदानीं कर्तुमुचितं क्षौरकर्मादिकं च यत् ततो नृपाज्ञया सर्वं नित्यकृत्यं समाप्य च शुक्लाम्बरधरोऽन्धरौ शीघ्रं सभामध्ये समागतौ ततो नृपवरः श्रीमान् स्वर्णरत्नविभूषणैः पुरस्कृत्य वणिक्पुत्रौ वचसा प्रीणयन् भृशं पुरानीतं यद्द्रव्यं द्विगुणीकृत्य दत्तवान् प्रोवाच तौ ततो राजा गच्छ साधो निजाश्रमम् राजानं प्रणिपत्याह गन्तव्यं त्वत्प्रसादतः श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां पञ्चमः सूतुवाच यात्रां कृत्वा ततः साधुर्मङ्गलाचारपूर्विकां ब्राह्मणाय धनं दत्त्वा सहर्षं नगरं ययौ कियद्दूरे गते साधो सत्यनारायणः प्रभो जिज्ञासां कृतवान् साधो किमस्ति तरणौ तव ततो महाजनो मत्तो हीलया च प्रहस्य च कथं पृच्छसि भो दण्डिन्मुद्रां किं लब्धुमिच्छसि लतापत्रादिकं चैव वर्तते तरणौ मम निष्ठुरं च वचः श्रुत्वा सत्यं भवतु त्वद्वचः एवमुक्त्वा ततः गतः शीघ्रं दण्डी तस्य समीपतः गते दण्डिनि साधुश्च कृतनित्यक्रियस्तदा उत्थितां तरणीं दृष्ट्वा विस्मयं परमं ययौ लतापत्रादिकं दृष्ट्वा मूर्छितो न्यपतद्भुवि लब्धसंज्ञो वणिक्पुत्रः ततः चिन्तान्वितो भवत् जामाता दुहितुः कान्तो वचनं चेदमब्रवीत् किमर्थं कुरुषे शोकं शापो दत्तस्य दण्डिना शक्यते तेन सर्वं हि कर्तुं हर्तुं न संशयः अतः तच्छरणं याहि वाञ्छितार्थो भविष्यति जामातुस्य वचः श्रुत्वा तत्सकाशं गतस्तदा दृष्ट्वा तु दण्डिनं भक्त्या नत्वा प्रोवाच सादरं मया दुरात्मना देव मुग्धेन तव मायया यदुक्तं तद्वचो नाथ दोषं मे क्षन्तुमर्हसि यतः परहिताः सर्वे क्षमासारा हि साधवः पुनः पुनस्ततो नत्वा रुरुध शोकविह्वलः तमुवाच ततो दण्डी विलपन्तं विलोक्य च मा रोजी शृणु मे वाक्यं मम पूजा बहिर्मुखः माम् अवज्ञाय दुर्बुद्धे लब्धं दुःखं मुहुर्मुहुः तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः साधुरुवाच
तन्माया मोहिता सर्वे ब्रह्माद्यास्त्रिदिवौकसः न जानन्ति गुणं रूपं तवाश्चर्यमिदं विभो। मूढोऽहं प्राक् कथं जाने मोहितस्तव मायया प्रसीद पूजयिष्यामि यथा विभवविस्तरैः। पुत्रं वित्तं च संवृत्तिं पाहि मां शरणागतं श्रुत्वास्तवादिकं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्तरधीयत। ततोऽसौ नावमारुह्य दृष्ट्वा रत्नादिपूरितां कृपया सत्यदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधि हर्षेण महता साधुः प्रयाणं च अकरोत्तदा। नावं संवाह्य वेगेन स्वदेशम् अगमत्तदा तदोजामातरं प्राह पश्य वत्सपुरीं मम दूतं च प्रेषयामास निजवित्तस्य रक्षकं। ततोऽसौ नगरं गत्वा साधोर्भार्यां विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा बद्धाञ्जलिस्तदा। ततेतु नगरस्यैव जामात्रा सहितो वणिक् आगतो बन्धुवर्गैश्च धनैर्बहुविधैस्तदा। श्रुत्वा दूतस्य तद्वाक्यं महाहर्षयुता सती सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधुसन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गता सापि पतिं प्रति। तेन रुष्टः सत्यदेवो भर्तारं तरणीं तथा संहृत्य च धनैः सार्धं दरे तस्मिन् न्यमज्जयत्। ततः कलावती कन्या नावलोक्य निजं पतिं शोकेन महता तत्र रुदन्ती चापतद्भुवे। दृष्ट्वा तथाविधां कन्यां नो दृष्ट्वा तत्पतिं भीतेन महता साधुः किमाश्चर्यमिदन्तिजे। चिन्त्यमानाश्च ते सर्वे बभूवुस्तरिवाहकाः। ततो लीलावती साध्वी दृष्टा च विह्वला सती विलालापाचि दुःखेन भर्तारं चेदमब्रवीत्। इदानीं नौकया सार्धम् अदृश्यो भूदलक्षितः न जाने केन देवेन हीलया चापहारितः। सत्यदेवस्य माहात्म्यं किं वा ज्ञातुं न शक्यते इत्युक्त्वा विललापाथ तत्रत्यैः स्वजनैः सह। ततो लीलावतीं कन्यां क्रोडे कृत्वा रुरोध च। ततः कलावती कन्या नष्टे स्वामिनि दुःखिता गृहीत्वा पादुकां तस्यानुगन्तुं च मनोदधे। कन्यायाश्चरितं दृष्ट्वा सभार्यः सज्जनो वणिक् अतिशोकेन सन्तप्तः चिन्तयामास धर्मविद्। हृतो हि सत्यदेवेन जामाता सत्यमायया सत्यपूजां करिष्यामि यथा विभवविस्तरैः इति सर्वान् समाहूय कथयंश्च मनोरथं नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः। ततः तुष्टः सत्यदेवो गगनाद्वणिजं प्रति जगाद्वचनं चेदं नैवेद्यं चावमन्य च। आगता स्वामिनं द्रष्टुम् अतो अदृश्योऽभवत्पतिः। गृहं गत्वा प्रसादं च भुक्त्वा चायाति चेत् पुनः लब्धभर्तृसुता साधो भविष्यति न संशयः। ततः तत्प्राणदं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसादं प्रतिगृह्य च अपश्यत् पुनरागत्य पतिं नाभिजनैः सह। ततः कलावती तुष्टा जगाद पितरं प्रति एहितात गृहं यामो विलम्बं कुरुषे कथं। तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टोऽभूत् वणिक्सुतः। पूजनं सत्यदेवस्य कृत्वा बहुविधानतः धनैर्बन्धुजनैः सार्धं जगामो निजमन्दिरं। मासि मासि च सङ्क्रान्त्यां पूजां कृत्वा यथाविधि इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। अथ चान्यत् प्रवक्ष्यामि शृणुध्वं मुनिषत्तमाः। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां षष्ठः
आसीद्वंशध्वजो राजा प्रजापालनतत्परः प्रसादं सत्यदेवस्य दुःखं त्यक्त्वा दुःखम् अवापसः एकदा स वनं गत्वा हत्वा बहुविधान् मृगान् आगत्य वटमूले च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टाः नृत्यगीतपरायणाः राजा दृष्ट्वा तु दर्पेण न आगतो न नामसः ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वैः यथेप्सितम् तत्प्रसादं परित्यज्य राजा दुःखम् अवाप्तवान् तस्य पुत्रशतं नष्टं धनधान्यादिकं च यत् ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृप तद्व्रतस्य प्रभावेण धनपुत्रान्वितोऽभवत् इह लोके सुखं भुक्त्वा पश्चात् सत्यपुरं ययौ य इदं कुरुते सत्यव्रतं परमदुर्लभं शृणोति च कथां पुण्यां भक्तियुक्तेन चेतसा धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेवं न संशयः ईप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत् इति वः कथितं विप्राः सत्यनारायणव्रतं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजाफलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं तमेव हि सत्यनारायणं केचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषाम् ईप्सितप्रदं य इदं पठते नित्यं शृणोति मुनिषत्तमाः तस्य नश्यन्ति पापानि सत्यदेवप्रसादतः श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां सप्तमः श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथा समाप्ता।